श्रीगुरुभ्यो नमः। शब्द इति चेन्न अतः प्रभवात् प्रत्यक्षानुमानाभ्याम् शब्दे विरोधम् आशंक्य परिहरति। पूर्वं कर्मणि विरोधो भवति इत्युक्तं। कर्मणि विरोधो भवति कदा देवतायाः विग्रहवत्वस्वीकारे कर्मसु विरोधो भवति इत्युक्त्वा परिहारः दत्तः। इदानीं शब्दे विरोधो भवति इत्युक्त्वा परिहारः दीयते। शब्द इति चेत् नातः प्रभवात् प्रत्यक्षानुमानाभ्यां मा नाम विग्रहवत्वे देवादीनाम् अभ्युपगम्यमाने कर्मणि कश्चित् विरोधः प्रसञ्जि। विरोधः मा प्रसञ्जि। देवादीनां विग्रहवत्वस्वीकारे कर्मणि कश्चित् विरोधः न भवति चेत् मा भवतु। शब्दे तु विरोधः प्रसज्येत। शब्दे तु विरोधः प्रसज्येत। कथम्? औत्पत्तिकं हि शब्दस्यार्थेन सम्बन्धमाश्रित्य अनपेक्षत्वादिति वेदस्य प्रामाण्यं स्थापितम्। वेदस्य प्रामाण्यभङ्गो भवति इत्याशयः। शब्दे विरोधो भवति इत्युक्ते वेदस्य प्रामाण्यभङ्गो भवति। यतोहि वेदस्य प्रामाण्यरक्षणाय औत्पत्तिकस्तु शब्दस्यार्थेन सम्बन्धः इत्येवं जैमिनिना सूत्रं प्रणीतम्। तत्र शब्दार्थसम्बन्धस्य औत्पत्तिकत्वं स्वाभाविकत्वं वक्तव्यं, नित्यत्वं वक्तव्यं। तद् वक्तुं न शक्यते इदानीम्। औत्पत्तिकं शब्दस्य अर्थेन सम्बन्धम् आश्रित्य अनपेक्षत्वात् इति वेदस्य प्रामाण्यं स्थापितम्। अनपेक्षत्वात् नाम पुरुषबुद्ध्यनपेक्षत्वात्। शब्दार्थसम्बन्धस्य पुरुषबुद्ध्यपेक्षत्वं नास्ति इत्यादिकं सर्वं समर्थितमस्ति तत्र पूर्वतन्त्रे। इदानीं तु विग्रहवती देवता अभ्युपगम्यमाना यद्यपि ऐश्वर्ययोगात् युगपदनेककर्मसम्बन्धीनि हवींषि भुञ्जीत तथापि विग्रहयोगात् अस्मदादिवत् जननमरणवती सा इति नित्यस्य शब्दस्य नित्येनार्थेन नित्ये सम्बन्धे प्रतीयमाने यद्वैदिके शब्दे प्रामाण्यं स्थितं तस्य विरोधः स्यात्। स्पष्टं? जननमरणवती स्यात्। तर्हि कस्यापि शब्दस्य केनापि अर्थेन सह नियतः सम्बन्धो नास्ति। इदानीन्तन इन्द्रः किञ्चिदनन्तरम् इन्द्रो न अन्यः एव स्यात्। एवं खलु? तत्र मीमांसकानामपि आशयः कः? शब्द एव देवता इत्युक्ते देवलोके भोगं भुञ्जानाः देवाः शब्दरूपाः भवन्ति इति न। तर्हि भोग एव न स्यात् खलु, कर्मणां फलमेव न स्यात्। तत्र देवलोके भोगं भुञ्जानाः इन्द्रो वा वरुणो वा यः कोऽपि तत्तद्देवशरीरं प्राप्य सम्यक् भोगं भुञ्जतां। नाम कर्मसु ये अङ्गभावं भजन्ते ते देवलोके भोगं भुञ्जानाः इत्यत्र प्रमाणं नास्ति इति। ते अन्ये लोकविशेषे ये भोगम् अनुभवन्ति ते अन्ये इति। इदानीं तदैव ऐक्यम् उच्यते चेत् क्लेशः। ऐक्यम् उच्यते खलु, शब्दार्थसम्बन्धः उच्यते। स एव देवलोके ये इन्द्रादयः विग्रहवन्तः भोगं भुञ्जानाः भवन्ति तेषामेव कर्माङ्गत्वम् इति आयाति। इदानीम् युगपदनेकशरीरस्वीकारः इत्यादिकं देवानां देवयोनिषु प्राप्तजन्मनां विभूतिः खलु उच्यते। तर्हि ते एव कर्माङ्गभूताः इति आयातम्। तदानीं तेषां जननमरणादिकं वक्तव्यम्। अस्मदादिवत् शरीरनाश एव मरणम् इत्येवं अन्ततो गत्वा जन्मपरिसमाप्तिर्वक्तव्या। मरणम् यद्यपि व्यवहारो नास्ति न तत्र त्वं जरया बिभेति इति कठोपनिषदि तत्र त्वं नासि तत्र इति। यमः नास्ति, यमग्राह्यत्वं नास्ति इत्युच्यते। मास्तु यमग्राह्यत्वं नास्ति इति कृत्वा तत्रैव यत्र यमग्राह्यत्वं तत्रैव मरणव्यवहारः इति स्वीकुर्मश्चेदपि परिसमाप्तिर्वक्तव्या देवलोकभोगस्य। अनित्यत्वं तु अवश्यं वक्तव्यं। तर्हि इदानीन्तनः यः इन्द्रः सः कालान्तरे इन्द्रो न भवति, अन्ये एव स्यात्। इत्येवं रीत्या वैदिकानाम् इन्द्रादिशब्दानां स्थिरे एकेन अर्थेन स्थिरः सम्बन्धः वक्तुं न शक्यते।
शब्दानां तर्हि शब्दनित्यत्वमपि न उपपादयितुं शक्यते इति शब्दार्थसम्बन्धनित्यत्व उपपादनाय अवश्यम् अर्थेनापि नित्येन भवितव्यम् अतः देवतायाः विग्रहवत्वं न स्वीकर्तव्यम् इति शङ्काभिप्रायः अर्थस्य अनित्यत्वे सम्बन्धस्य अनित्यत्वं स्यात् शब्दस्य कथम् अनित्यत्वं स्यात् शब्दस्य अनित्यत्वं स्वरूपेण न स्यादपि परन्तु शब्दस्य नियतार्थप्रतिपादकत्वम् अपेक्षते वेदस्य प्रामाण्याय अन्यथा किं भवति पश्यतु सामान्यविषयः सरलतया वक्तुं शक्यते वैदिकस्य शब्दस्य कः अर्थः इति पृष्टे अद्य एकः अर्थः अन्यः श्वः अन्यः अर्थः इति भविष्यति किल इन्द्रः भिन्नश्चेत् अद्य इदानीन्तन वैदिकशब्दः इदानीन्तनः इन्द्रशब्दः इन्द्रत्वावच्छिन्नः अर्थः घटशब्दस्य कः अर्थः घटत्वावच्छिन्नः अतः किं कर्तव्यं तर्हि अस्य समाधानमपि स्पष्टमेव किम् आकृतौ शक्तिर्वक्तव्या जातौ शक्तिर्वक्तव्या व्यक्तौ शक्तिस्वीकारे अयं क्लेशः व्यक्तिभेदेन भिन्नार्थवाचकत्वं तदेव व्यक्तौ शक्ति इन्द्रव्यक्तिः काचन इन्द्रशब्देन उच्यमाना काचन व्यक्तिर्न किन्तु इन्द्रत्वम् इति वक्तव्यम् इन्द्रत्वं जातिर्वा उपाधिर्वा यथा कथञ्चित् तत्र अनुगतो धर्मः तावदेव विवक्षितं जातित्वेन परिभाषायां तात्पर्यं नास्ति इन्द्रत्वम् इति कश्चित् समानो धर्मः स्वीक्रियतां तेनैव शब्दस्य सम्बन्धः तर्हि इन्द्रत्वावच्छिन्नस्तु सर्वदा भवति इत्येवं शब्दार्थसम्बन्धस्य स्थिरत्वं नित्यत्वं वक्तुं शक्यते इति समाधानं दीयते नायमप्यस्ति विरोधः कस्मात् अतः प्रभवात् अत एव वैदिकात् शब्दात् देवादिकं जगत् प्रभवति इदानीं मया एकं समाधानम् उक्तं सूत्रकारेण अन्यदेव समाधानं दीयते इति प्रतीयते खलु शब्द इति चेत् न अतः प्रभवात् इति सत्यम् अन्यदेव समाधानं दीयते परन्तु इदं समाधानं मदुक्तसमाधाने भविष्यति पर्यवस्यति तत् कथमिति इदानीं ज्ञातुं शक्यते प्रथमतः किमुच्यते सूत्रकारेण शब्दप्रभवत्वं समर्थ्यते देवादीनां शब्दप्रभवत्वं समर्थ्यते अत एव हि वैदिकात् शब्दात् देवादिकं जगत् प्रभवति इति वैदिकात् शब्दादेव देवादिकं जगत् प्रभवति इत्युक्तम् इदानीम् अस्माकं शङ्का भवति आकृतेः शब्दार्थत्वात् इति समाधाने कर्तव्ये आकृतेः शब्दार्थत्वात् शब्द इति चेत् न आकृतेः शब्दार्थत्वात् शब्दे विरोधो भवति इति चेत् न आकृतिरेव शब्दार्थः तस्मात् विरोधो नास्ति इति वक्तव्यमासीत् तत्स्थाने सूत्रकारः अन्यदेव समाधानं ददाति कथमिदं सङ्गच्छते इति तत्र वक्ष्यमाणं विषयं पूर्वमेव वदामि तदा पठने सौकर्यं भवति सूत्रकाराणाम् एवम् आशयः आकृतेः शब्दार्थत्वं कथम् अवगतं तदर्थम् आकृतिः काचन अस्ति इति वक्तव्यं खलु एतेषु इन्द्रादीनाम् आकृत्यात्मना एकत्वं वक्तव्यं व्यक्त्यात्मना एकत्वाभावेपि इन्द्राकृतिस्तु समाना इन्द्रत्वाभिव्यञ्जक आकृतिः समाना अवयवसन्निवेशविशेषः इति मास्तु अवयवसन्निवेशविशेषोऽपि अनित्य एव खलु परन्तु अवयवसन्निवेशेपि किञ्चित् साजात्यमस्ति एवञ्च इन्द्रः इति प्रतीयमानः पदार्थः सर्वदा एकरूपः एवम् इति वक्तव्यं तदानीं तत्र शक्तिः वक्तुं शक्यते अनुगते तस्मिन् धर्मे शक्तिः वक्तुं शक्यते अथवा तदवच्छिन्नरूपेण शक्तिः वक्तुं शक्यते तत्तद्व्यक्तित्वेन शक्त्यस्वीकारेपि इन्द्रादिशब्दानाम् इन्द्रत्वे वा इन्द्रत्वावच्छिन्ने वा यथा सम्प्रदायं शक्तिः वक्तुं शक्यते तत्र मतभेदः अस्तु नाम आकृतौ शक्तिः इत्यपेक्षया इन्द्रत्वावच्छिन्ने जात्यावच्छिन्ने शक्तिः तत् सौकर्यानुसारं भवतु आकृतावेव भवतु कः क्लेशः आकृतिः नाम अवयवसंस्थानं अवयवसंस्थानं न जातिः इति विवक्षा अनुगतधर्मः इत्येव आकृतिर्नाम जातिमेव आकृतिं प्राहुः व्यक्तिराक्रियते यया इति श्लोकवार्तिकम् आकृतिः इति प्राचीनपदं जातिः इत्यर्थे प्रयुज्यते जातिः इत्यस्यापि अनुगतधर्मः इत्यत्र तात्पर्यं मया पूर्वमुक्तं
एवञ्च कश्चित् अनुगतः स्वरूपविशेषः परिचायकं किञ्चित् रूपम् अस्ति इति तावन्मात्रं वक्तव्यं। तर्हि तादृशं रूपमादाय शब्दार्थसम्बन्धो घटनीयः। परन्तु एतादृशं किञ्चित् रूपमस्ति इत्यत्र किं प्रमाणम् इत्यस्य अर्थः कः? प्रश्नस्य अभिप्रायः अयम्, इन्द्रः इति यः वर्तते सः प्रतिपर्यायम् एकः इन्द्रः गच्छति, अन्यः इन्द्रः आगच्छति तस्यां पदव्याम् इति मन्यताम्। प्रतिपर्यायं तस्य स्वरूपम् एकमेव इत्यत्र किञ्चित् प्रमाणमस्ति वा? यदि स्यात् तर्हि तस्मिन् अनुगते स्वरूपे शक्तिः वक्तुं शक्येत। तत्रैव किं प्रमाणं? तादृशं किञ्चित् अनुगतं स्वरूपमस्ति अथवा एकरूप एव भवति सः इन्द्रः इत्यत्र किं प्रमाणम् इत्यपेक्षायां तत् साक्षात् सूत्रकारेण उच्यते। यतः इन्द्रादीनां वेदप्रभवत्वं ज्ञायते। वेदप्रभवत्वं ज्ञायते इत्यस्य अर्थः कः? वेदानुकूलेन सृज्यमानं वेदगतं वर्णनं दृष्ट्वैव प्रजापतिः इन्द्रादीनां शरीरं करोति इति सरलतया उच्यते चेत् अयमेव अर्थः। वेदगतं वर्णनं दृष्ट्वा एव इन्द्रः कथं भवेत्, देवः कथं भवेत्, मनुष्यः कथं भवेत्, व्याघ्रः कथं भवेत् इति स्रष्टा वेदः प्रथमतः भासते तस्य। एवमेव सृष्टिक्रमः। कल्पादौ स्रष्टुः वेदः प्रथमं प्रतिभासते परमेश्वरानुग्रहवशात्। वेदे प्रतिभासमाने तद्गतशब्दैः प्रपञ्चरचना कथं कर्तव्या इति ज्ञायते। अनन्तरं प्रपञ्चस्य सृष्टिं करोति इति क्रमः यदा स्वीक्रियते तर्हि अनेन इदं सिद्ध्यति तत्र समाना आकृतिर्भवति इति। कुतः? वेदस्तु समानः, प्रतिकल्पं तेन स्मर्यमाणः वेदः समानः, तद्गताः शब्दाश्च समानाः। तर्हि तान् शब्दान् स्मृत्वैव यदि सः प्रपञ्चं करोति तर्हि तत्र सृज्यमानस्य देवादेरपि समानरूपता वक्तुं शक्यते इति एतावत् दूरम् आलोचनीयम्। अन्यथा इदम् असङ्गतमिव समाधानं प्रतीयेत। प्रजापतिशरीरस्य ऐकरूप्यं कथं भवति तर्हि? प्रजापतिशरीरस्य वा? सः हिरण्यगर्भः खलु? अस्तु। समष्टि सूक्ष्मशरीरोपहितत्वं प्रतिपादितं वेदे एव। तावदेव। स्थूलशरीरं मास्तु, सूक्ष्मशरीरोपहितत्वं खलु उक्तं। स्थूलशरीरस्वीकारेपि समष्टिस्थूलशरीर उपहितस्तु पश्चादेव भविष्यति। स्थूलशरीराणां तत्तत् प्राणिनाम् भोगायतनानि सृष्ट्वा तदनन्तरमेव विराट् सिद्ध्यति। हिरण्यगर्भः खलु ततः पूर्वं सिद्ध्यति। एवं कल्पयितुं शक्यते। सूक्ष्मशरीरोपहितत्वं तस्य द्रष्टव्यमिति नास्ति। नास्ति। तदेव पंचीकृतभूतसृष्टिः ईश्वरेण क्रियते तदानीम् अयं सृष्टः भवति। स्पष्टं खलु? क्रमः समीचीनः अस्ति। इदानीं पठामः। अत एव वैदिकात् शब्दात् देवादिकं जगत् प्रभवति। अत एव अतः प्रभवादित्यस्ति सूत्रे। शब्द इति चेत् शब्दे इति चेत् इति योजनीयं। शब्दः इति चेत् इति न, शब्दे इति चेत् शब्दे विरोधो भवति इति चेत् न। अतः प्रभवात् अतः प्रभवात् इत्यस्य शब्दादेव प्रपञ्चस्य उत्पद्यमानत्वात्। शब्दात् नाम वैदिकात् शब्दात् एव प्रपञ्चस्य उत्पद्यमानत्वात्। कथम् एतत् ज्ञायते इत्युक्ते प्रत्यक्ष अनुमानाभ्यां। प्रत्यक्षं श्रुतिः, अनुमानं स्मृतिः। एवं व्याख्यानं करिष्यति। मध्ये शङ्का। ननु जन्माद्यस्य यतः इत्यत्र ब्रह्मप्रभवत्वं जगतः अवधारितं कथमिह शब्दप्रभवत्वम् उच्यते? ब्रह्मप्रभवत्वं खलु प्रपञ्चस्य। इदानीं शब्दप्रभवत्वम् उच्यते। किमिदं विरुद्धं वर्तते खलु इति शङ्का। अपि च यदि नाम वैदिकात् शब्दादस्य प्रभवः अभ्युपगतः कथम् एतावता विरोधः शब्दे परिहृतः? अनेन शब्दे विरोधः परिह्रियते इत्यस्य अर्थः कः? वैदिकात् शब्दादेव प्रपञ्चस्य सृष्टिर्भवति। अस्तु नाम मया किं पृष्टं, भवता किम् उत्तरं दीयते इति मया समाधानम् उक्तम्। एतदर्थमेव इयम्, अन्यथा इयं शङ्का तिष्ठति। शब्दप्रभवत्वं किमर्थम् उच्यते? आकृतिसिद्ध्यर्थम्। आकृतौ सिद्धायां खलु तत्र शक्तिः वक्तव्या, तदर्थमेव इति। कथम् एतावता विरोधः शब्दे परिहृतः? यावता वसवो रुद्रा आदित्या विश्वे देवा मरुतः इत्येते अर्थाः अनित्या एव उत्पत्तिमत्वात्। तेषाम् अनित्यत्वम् इदानीमपि तिष्ठत्येव।
शब्दप्रभवत्वे सति नित्यत्वम् आयाति वा नास्ति खलु इति तदनित्यत्वे च तद्वाचिनां वैदिकानां वस्वादिशब्दानाम् अनित्यत्वं केन निवार्यते? तेषाम् अर्थानाम् अनित्यत्वे शब्देनापि अनित्येन भवितुं शक्यं शब्दस्यापि नित्यत्वं निरूपयितुं न शक्येत नाम नियतार्थसम्बन्धित्वेन नित्यत्वं वक्तव्यं तद् वक्तुं न शक्यते शब्दस्यापि प्रसिद्धं हि लोके तदनित्यत्वे नाम शब्दानित्यत्वे शब्दस्य नित्यत्वं नाम किं विवक्षितं नियतानुपूर्वीकत्वम् एवं नियतानुपूर्वीकत्वं कदा संरक्षणीयं भवति नियतार्थसम्बन्धे सति अन्यथा या काचन आनुपूर्वी यदा कदापि स्वेच्छया क्रियताम् इत्यपि भविष्यति तदनित्यत्वे नाम अर्थस्य अनित्यत्वे तद्वाचिनां वैदिकानां वस्वादिशब्दानाम् अनित्यत्वं केन निवार्यते? केन निवार्यते यथा कथञ्चित् आनुपूर्वी यथेच्छं येन केनापि प्रयुज्यताम् इत्यपि भविष्यति प्रसिद्धं हि लोके देवदत्तस्य पुत्रे उत्पन्ने यज्ञदत्त इति तस्य नाम क्रियते स्वेच्छया इति तत्र नियामकं किमपि नास्ति स्वेच्छैव नियामिका पितुः इच्छा तद्वदेव स्यात् यथेच्छम् अर्थसम्बन्धित्वं शब्दानाम् उच्यते अनित्यत्वम् अवगम्यते एतस्मात् आम् आम् तदेव यज्ञदत्तः इति शब्दस्य अनित्यत्वम् अवगम्यते सः तस्य अर्थस्तु इदानीमेव उत्पन्नः तस्य पुत्रः आम् अत एव यज्ञदत्तशब्दः साङ्केतिकः अनादिसम्बन्धस्तस्य नास्ति किमर्थम् अनादि अर्थो नास्ति इदमिदानीम् उत्पन्नः शिशुः शब्दस्य अर्थश्चेत् सः शब्दः कथं तस्य नाम भवतु इत्युक्ते तदीय इच्छानुसारेण किञ्चित् अक्षरसमुदायः कल्प्यते तावदेव पुरुषप्रवेशो जातः इति साङ्केतिकत्वं स्यात् तद्वदेव वैदिकशब्दस्यापि स्यात् वाच्यस्य अर्थस्य अनित्यत्वे साङ्केतिकत्वं तस्मात् अपौरुषेयत्वं शब्द प्रत्येकं पदस्यापि इष्यते नाम अस्य पदस्य अयमर्थः इति केनचित् पुरुषेण सङ्केतितश्चेत् सः किमभिप्रेत्य सङ्केतितवान् इति यावता न ज्ञायते तावता तत्र तदधीनत्वमेव आयाति अपि च अस्माभिः किमर्थम् अन्यस्मिन् अर्थे न सङ्केतयितव्यम् इत्यपि स्यात् तेन पुरुषेण तथा सङ्केतितम् अस्माभिः एवं सङ्केत्यते इत्युक्ते तत् नियत एकार्थबोधकत्वं तस्य संरक्षणीयम् इत्यत्र किमपि प्रमाणं न भवति तर्हि यथा कथञ्चित् यस्य एकश्चन अर्थः प्रतीयते सः वर्ण्यतां वेदात् इति भविष्यति अतो गत्वा प्रामाण्यहानिरेव अतः यथा आनुपूर्व्याः अपौरुषेयत्वं तथा सङ्केतस्यापि अर्थसङ्केतस्यापि अपौरुषेयत्वं वर्तते शब्दार्थसम्बन्धः अतएव सङ्केत पुरुषेच्छा इति न वक्तव्यमिति अनादिस्सम्बन्धो वक्तव्यः तस्मात् विरोध एव शब्दे इति चेत् विरोध एव शब्दे इति चेत् न इदानीं विरोधो न परिहृतः इति विरोधपरिहाराय अतः प्रभवत्वम् उक्तम् अतः प्रभवत्वं नाम इदमेव वेदात् प्रभवत्वं तत् किमिति नोक्तं परन्तु कथञ्चित् विरोधः इत्युक्ते अङ्गत्वविरोधः इति वा इदानीं प्रामाण्यविरोधः शब्दे विरोधो नाम प्रामाण्यविरोधः इत्यर्थः अयम् अन्यः प्रश्नः एवं नाम विग्रहादिमत्वस्वीकारे शब्दस्य अप्रामाण्यं स्यात् अयमेव विरोधः अर्थस्य अनित्यत्वात् इति तस्य दोषस्य परिहाराय अतःप्रभवात् इति सूत्रकारेण उक्तम् अतःप्रभवो नाम कः अतःप्रभवत्वं नाम इदमेव इति वर्णितम् एवं सत्यपि विरोधस्तु न परिहृतः खलु इति पुनः शङ्का तस्मात् विरोध एव शब्दे इति चेत् न गवादिशब्दात् अर्थसम्बन्धनित्यत्वदर्शनः न हि गवादिव्यक्तीनाम् उत्पत्तिमत्वे तदाकृतीनामप्युत्पत्तिमत्वं स्यात् इदानीं मार्गे आगतं गवादिव्यक्तीनाम् उत्पत्तिमत्वेपि तद् आकृतीनाम् उत्पत्तिमत्वं नास्ति किल इदानीं विरोधः इत्युक्ते अत्र प्रामाण्यविरोधः इत्यर्थः एवम् अङ्गत्वं शब्दस्य विरुद्धम् इति अभिप्रायः नास्ति नास्ति सूत्रेपि तथैव
इति चेन्न न हि गवादिव्यक्तीनाम् उत्पत्तिमत्वे तदाकृतीनामप्युत्पत्तिमत्वं स्यात् नैव स्यात् द्रव्यगुणकर्मणां हि व्यक्तयः एव उत्पद्यन्ते न आकृतयः आकृतिभिश्च शब्दानां सम्बन्धो न व्यक्तिभिः इदानीम् अत्र आकृतिशब्देन जातिः उच्यते वा उत जात्यभिव्यञ्जक जातिरेव उच्यते आकृतिभिश्च शब्दानां सम्बन्धो न व्यक्तिभिः व्यक्तीनाम् आनन्त्यात् सम्बन्धग्रहणानुपत्तिः युक्त्यन्तरम् व्यक्तिषु उत्पाद्यमानासु अप्याकृतीनां नित्यत्वान् न गवादिशब्देषु कश्चित् विरोधो दृश्यते आकृतेः नित्यत्वात् व्यक्तीनाम् उत्पत्तिमत्वस्वीकारेऽपि शब्दस्य नियतार्थसम्बन्धः निरूपयितुं शक्यते तथा देवादिव्यक्तिप्रभवाभ्युपगमेऽपि व्यक्तिषु उत्पद्यमानासु अपि आकृतीनां नित्यत्वात् न गवादिशब्देषु कश्चित् विरोधः दृश्यते तथा देवादिव्यक्तिप्रभवाभ्युपगमेऽपि आकृतिनित्यत्वात् न कश्चित् वस्वादिशब्देषु विरोधः इति द्रष्टव्यम् देवादीनां व्यक्तीनां तत्र उत्पत्ति अनित्यत्वेपि आकृतेः नियतत्वात् नित्यत्वात् तद्वाचकशब्देषु विरोधो नास्ति प्रामाण्यविरोधः नास्ति इति द्रष्टव्यम् अनियतार्थबोधकत्वेन प्रामाण्यं नास्ति इति न तदेव आकृतिविशेषस्तु देवादीनां मन्त्रार्थवादादिभ्यः विग्रहवत्वाद्यवगमादवगन्तव्यः आकृतिविशेषः कः इति तत्र मन्त्रादिकमेव प्रमाणम् स्थानविशेषसम्बन्धनिमित्ताश्च इन्द्रादिशब्दाः सेनापत्यादिशब्दवत् इन्द्रादिशब्दाः सेनापतिः इति शब्दस्य नियतः कोऽपि अर्थो नास्ति व्यक्तिः नियता नास्ति परन्तु सेनापतित्वं नियतं सेनापतित्वमेव जातिः नैयायिकः जातिः इति न स्वीकुर्यात् तदन्यत् अत्र तु अनुगतधर्मः इत्येव विवक्षा स्थानविशेषसम्बन्धनिमित्ताश्च इन्द्रादिशब्दाः सेनापत्यादिशब्दवत् ततश्च यो यस्तत्तत् स्थानमधिरोहति सः तत्त्वस्थानमधिरोहति सः इन्द्रादिशब्दैः अभिधीयते इति न दोषो भवति इन्द्रः इति एका पदवी इत्युच्यते खलु तथा न च इदं शब्दप्रभवत्वं ब्रह्मप्रभवत्ववत् उपादानकारणाभिप्रायेण उच्यते सः विरोधः परिहर्तव्यः जन्माद्यस्येतः इत्यत्र ब्रह्मप्रभवत्वं किल प्रपञ्चस्य उक्तं मध्ये शङ्का तत् समाधानम् उच्यते तेन विरुद्धम् अत्र उच्यते इति न चिन्त्यताम् शब्दप्रभवत्वं नाम शब्दोपादानकत्वम् इत्यर्थो न द्वितीयप्रश्नस्य समाधानम् आदौ उक्तम् इदानीं कथं तर्हि स्थिते वाचकात्मना नित्ये शब्दे नित्यार्थसम्बन्धिनी शब्दव्यवहारायोग्य अर्थव्यक्तिनिष्पत्तिः शब्दव्यवहारयोग्य योग्य अर्थव्यक्तिनिष्पत्तिः अतः प्रभवः इत्युच्यते अतः प्रभवः इत्यनेन इदमेव उच्यते शब्दस्तु अनादिः वेदशब्दः नित्यः स्थितः सः अभिव्यज्यते प्रथमतः तेन शब्दव्यवहारयोग्या अर्थव्यक्तिः निष्पद्यते इति शब्दः प्रथमं निष्पद्यते नाम प्रजापतेः प्रतीयते तां प्रतीतिं प्रमाणीकृत्य सः अर्थान् करोति पूर्वं मया उक्तरीत्या अभिन्ननिमित्तोपादानत्वं शब्दस्य उच्यते इति किमपि नास्ति तदादा एव प्रश्नः कृतः कथं तर्हि स्थिते वाचकात्मना नित्ये शब्दे नित्यार्थसम्बन्धिनि नित्ये शब्दे स्थिते सति वाचकात्मना स्थिते सति शब्दव्यवहारयोग्य अर्थव्यक्तिनिष्पत्तिः अतः प्रभवः इत्युच्यते नाम तत्र पञ्चम्याः उपादानत्वार्थकत्वं नास्ति तर्हि कः अर्थः निमित्तत्वं प्रयोजकत्वं वा निमित्तत्वमपि नास्ति प्रयोजकत्वं शब्दोपस्थितिपूर्वकमेव अर्थसृष्टिः इति कथं पुनरवगम्यते शब्दात् प्रभवति कथं तर्हि इति चोद्यम् एवं कथं तर्हि तावत्पर्यन्तं चोद्यं तस्य समाधानं स्थिते वाचकात्मना इति एवमेवं कथं तर्हि इति शिष्यप्रश्नः तस्य समाधानं स्थिते वाचकात्मना नित्ये शब्दे एवं रीत्या उत्तरं कथं शब्दप्रभवत्वं तर्हि इति चेदेव एवं
कथं पुनरवगम्यते शब्दात् प्रभवति जगति प्रत्यक्षानुमानाभ्यां नाम शब्दप्रयोज्या एव सृष्टिः जगत् सृष्टिः इति कथम् अवगम्यते प्रत्यक्षानुमानाभ्यां प्रत्यक्षं श्रुतिः प्रामाण्यं प्रत्यनपेक्षत्वात् प्रत्यक्षशब्देन बहुत्र श्रुतिरुच्यते तत्र गौणप्रयोगः श्रुतिः इत्यर्थे प्रत्यक्षम् इति पदं सूत्रकारेणैव प्रयुक्तं गौणप्रयोगः कः गुणः इति उक्ते प्रामाण्यं प्रत्यनपेक्षत्वगुणयोगेन प्रामाण्यं प्रत्यनपेक्षत्वं स्वातन्त्र्येण प्रामाण्यम् अन्यनिरपेक्षत्वमिति अनुमानं तु प्रत्यक्षम् उपजीव्य प्रवर्तते प्रत्यक्षं तु स्वयमेव प्रवर्तते चक्षुषः उद्घाटनमात्रं पर्याप्तम् इतिवत् श्रुतेरपि प्रामाण्यं प्रत्यनपेक्षत्वमस्ति इति कृत्वा श्रुतिरपि प्रत्यक्षशब्देन सूत्रकारेण गौण्या उच्यते इति प्रत्यक्षं श्रुतिः प्रामाण्यं प्रत्यनपेक्षत्वम् अन्य उपजीवकत्वं नास्ति इत्युक्ते तत्र शक्तिग्रहादि उपजीवकत्वम् अस्ति तदस्तु तत् प्रामाण्यं प्रति न शाब्दबोधनिष्पत्त्यर्थमेव शक्तिग्रहात्यपेक्षा प्रामाण्यं प्रति नास्ति अनुमानं स्मृतिः प्रामाण्यं प्रति सापेक्षत्वात् स्मृतेः प्रामाण्यं श्रुतिसापेक्षं भवति इति कृत्वा अनुमानशब्देन स्मृतिरुच्यते ते हि शब्दपूर्वं सृष्टिः दर्शयतः ते तत् प्रत्यक्षश्रुति न प्रत्यक्ष अनुमाने एव श्रुतिस्मृति इत्यर्थः किं दर्शयतः शब्दपूर्वां सृष्टिं दर्शयतः कथम् एते इति वै प्रजापतिर्देवानां सृजता देवान् असृजत असर्ग्रम् इति मनुष्यान् असर्ग्रम् इति मनुष्यान् इन्दव इति पितॄन् तिरः पवित्रमिति ग्रहान् श्रुतिरेव अशवः इति स्तोत्रं विश्वानि इति शस्त्रम् अभिसौभगा इत्यन्याः प्रजाः इति श्रुतिः एवम् अस्ति एतान् शब्दान् स्मृत्वा एते इति वै प्रजापतिः देवान् असृजत एते इति शब्दं स्मृत्वा एते इति अत्र अस्ति एते असर्ग्रम् इन्दवस्तिरः पवित्रम् अशवः विश्वान्यभिसौभगाः छन्दोगब्राह्मणे इति अस्ति अत्र इदं वाक्यं रत्नप्रभायाम् इत्येतन्मन्त्रस्थैः पदैः स्मृत्वा ब्रह्मा देवादीन् असृजत तत्र एते इति पदं सर्वनामत्वात् देवानां स्मारकम् असृग् अनन्तरं किमस्ति असृग्रम् इति असृग्रम् इति मनुष्यान् इति अस्ति खलु असृग्रम् इति पदं स्मृत्वा मनुष्यान् सृष्टवान् असृक् रुधिरं तत्प्रधाने देहे रमन्ते इति असृग्राः मनुष्याः एवम् अनन्तरं तद् एवमेव अर्थः उक्तः चन्द्रस्थानां पितॄणाम् इन्दुशब्दः स्मारकः इन्दुशब्दः इन्दुस्थानां चन्द्रस्थानां स्मारकः चन्द्रलोके विद्यमानानां पवित्रं सोम स्थानं स्वान्तस्तिरस्कुर्वतां ग्रहाणां तिरः पवित्रशब्दः इन्दव इति पितुः स्थिरः पवित्रमिति ग्रहान् ऋचः अश्नुवतां स्तोत्राणां गीतिरूपाणाम् आशुशब्दः एतेषां शब्दानां कथञ्चित् तत्र व्युत्पत्तिः वक्तव्या ऋच्यध्यूढं साम इति श्रुतेः स्तोत्रान्तरं नियोगं विशतां शस्त्राणां विषशब्दः स्तोत्रानन्तरं प्रयोगं विशतां तत्र स्तोत्रप्रयोगानन्तरमेव शस्त्रप्रयोगः सोमयागे द्रष्टुं शक्यते विश्वशब्दः इति खलु विश्वशब्दः तदेव स्तोत्रानन्तरं प्रयोगं विशन्ति शस्त्राणि इति ते विश्वाः किमपि व्युत्पत्तिः कल्पनीया इत्येव तत्र तावदेव विश्वानि इत्यस्ति सत्यं विश्वाः इति न विश्वानि सर्वत्र सौभाग्ययुक्तानाम् अभिसौभगशब्दः स्मारकः इति एवं रूपेण तत्र शब्दानाम् अर्थः ज्ञायते एतान् अर्थान् स्मृत्वा प्रजापतिः इदम् उदाहरणार्थम् उक्तं किञ्चित् प्रमाणं प्रदर्शनीयमिति प्रदर्शितं तावदेव अन्ततो गत्वा तात्पर्यम् एतावदेव शब्दं स्मृत्वा एव तस्य अर्थम् आलोच्य
तत्तत् पदार्थान् रचयति असृजत तर्हि किं भवति शब्देन प्रतिपाद्यमानः अर्थः समानश्चेत् सृज्यमानस्य पदार्थस्यापि समानं रूपं लभ्यते यो वेदे योकिलं जगत् निर्ममेतमहं वन्दे एवम् इदं बहुत्र लभ्यते यो एवं तत्रापि अस्ति तथा अन्यत्रापि स मनसा वाचं मिथुनं समभवत् इत्यादिना तत्र शब्दपूर्विका सृष्टिः श्राव्यते मनसा वाचं मिथुनं समभवत् मनसा वाचं मिथुनं समभवत् इत्युक्ते वाक्स्मरणं कृतवान् प्रथमतः अनन्तरमेव सृष्टिः कर्तुं शक्यते मनसा वाचं सः प्रजापतिः मनसा वाचं त्रयीमिथुनं समभवत् मनसो वाग्रूपं मिथुनं सम्भावितवान् इत्युक्ते आलङ्कारिकभाषा अस्ति तावदेव विषयस्त्वयमेव मनसा त्रयी प्रकाशिकां सृष्टिम् आलोचितवान् इत्यर्थः रत्नप्रभा प्रकाशितां सृष्टिम् आलोचितवान् त्रयी प्रकाशितां सृष्टिं त्रय्या वेदेन प्रकाशितां सृष्टिम् सृष्टिः प्रकाश्यते तत् सृष्टिवाक्यानि सः पर्यालोचयति प्रथमतः वाचं मिथुनं सम्भवति इत्युक्ते वाग्विषयकसङ्कल्प आलोचनं कृतवान् तावदेव सृष्टेः इत्यादिना तत्र शब्दपूर्विका सृष्टिः श्राव्यते स्मृतिरपि अनादिनिधना नित्या वाग् उत्सृष्टा स्वयंभुवा आदौ वेदमयी दिव्या यतः सर्वाः प्रवृत्तयः इति अनादिनिधना नित्या अनादिनिधना आदिश्च निधनञ्च आदिनिधने न विद्येते आदिनिधने यस्याः सा अनादिनिधना नित्या वाक् उत्सृष्टा स्वयंभुवा प्रथमतः वेदः आदौ वेदमयी दिव्या यतः सर्वाः प्रवृत्तयः ततः परमेव अग्रे कार्याणि यतः सर्वाः प्रवृत्तयः प्रयोज्याः सर्वाः प्रवृत्तयः एवम् उत्सर्गोप्ययं वाचः सम्प्रदाय प्रवर्तनात्मकः द्रष्टव्यः उत्सर्गोप्ययं वाचः सम्प्रदाय प्रवर्तनात्मको द्रष्टव्यः सम्प्रदाय प्रवर्तनं अनादिनिधनायाः इत्युक्ते सम्प्रदाय प्रवर्तनात्मकः एवम् अयम् उत्सर्गः इति शब्दप्रभवत्वं सम्प्रदाय प्रवर्तनमेव इदं अयं वाचः सम्प्रदाय प्रवर्तनात्मकः वाक् सम्प्रदायः श्रुतेः आनुपूर्व्यादिरक्षणम् एवमेव भवति अर्थेन नियतसम्बन्धे स्थिते उत्सर्गः इत्युक्ते सृष्टिः सर्गः वाग् उत्सृष्टा नित्या वाग् उत्सृष्टा इत्युक्ते नित्यस्य वाचः सृष्टिः तदेव उच्यते नित्यस्य वाचः सृष्टिः इत्युक्ते नित्यस्य सृष्टिः कथम् इत्युक्ते अनुस्मरणं तर्हि यथा सम्प्रदायं नाम अत्यन्तं आकाशादिवत् नित्यत्वम् आत्मवत् नित्यत्वम् इति न वेदस्य नित्यत्वं नाम किन्तु सम्प्रदायः समानः इति सम्प्रदायः समानो नाम कोऽर्थः अपरिवर्तनीय आनुपूर्वीकत्वम् आनुपूर्वीपरिवर्तनं विनैव अभिव्यक्तिं कृतवान् इत्यर्थः सृष्टिं कृतवान् इत्येव अस्तु सृष्टत्वमेव उच्यतां सृष्टत्वेपि तत्र आनुपूर्वीपरिवर्तनं विना सृष्टवान् यथा इदानीन्तनाः अपि यथा गुरुमुखाद् अधीतं तथैव आनुपूर्वीं प्रयुञ्जानाः भवन्ति यद्यपि कण्ठदाल्लु अभिगाधेनैव सा आनुपूर्वी क्रियते च न क्रियते इति न क्रियते तावता तस्य अनित्यत्वम् आगतम् इति न यतः अत्र नित्यत्वम् आनुपूर्वी नियतत्वरूपं विवक्षितं तस्मात् अयम् उत्सर्गः उत्सृष्टा इत्युक्तं खलु नित्यस्य उत्सृष्टत्वं नाम यथा सम्प्रदायं सृष्टत्वम् इदमेव विवक्षितम् तत्र सृष्टिः वर्णस्य वर्तते न तु आनुपूर्व्याः वर्णात्मकस्य शब्दस्य सृष्टिः आनुपूर्व्याः अपि सृष्टिरेव कुतो न आनुपूर्व्या अपि सृष्टिरेव खलु अत्र नित्यत्वं वेदस्य नित्यत्वं परिभाषायां निरूपितमन्ते तथा स्वीकृतं सजातीय सजातीय आनुपूर्वीम् अपेक्षैव उच्चार्यमाणत्वं
उच्चार्यमाणत्वं वर्णस्य वर्तते वर्णानुपूर्व्याः अपि अस्ति वर्णानुपूर्वी उच्चार्यते इत्यस्य कोऽर्थः क्रमबद्धतया वर्णाः उच्चार्यन्ते इति सः क्रमोऽपि पुरुष प्रयत्नसाध्य एव खलु पुरुषप्रयत्नसाध्योऽपि सः पुरुषप्रयत्नः समानः क्रियते तावदेव पर्याप्तम् अनादिधनायाः आनुपूर्वी क्षणघटिता एवम् आनुपूर्व्याः क्षणघटितत्वात् तस्याः नित्यत्वं नाम आकाशादिवत् नित्यत्वं कूटस्थनित्यत्वं नैव वक्तव्यं तदेव उच्यते आनुपूर्व्यपि सृष्टा इति किमर्थं वक्तव्यमिति सृष्टा नाम कण्ठदाल्वाद्यभिघातः तदर्थं नापेक्षते वा तदपेक्षते तद्वर्णस्य सृष्टौ अपेक्षते नियतः यः क्रमः वर्तते तस्य सृष्टिः नापेक्षते सृष्टिर्नाम किं तदुत्तरं बुद्धिपूर्वकं वर्णान्तरस्य उच्चारणं क्षणसृष्टिर्नाम न हि क्षणः साक्षात् सृष्टुं शक्यते किन्तु क्षणे उत्तर अग्निः इत्यत्र अकारोत्तरम् अव्यवहितक्षणे गकारस्य उच्चारणं यथा स्यात् तथा कण्ठताल्वाद्यभिघातः क्रियते चेत् क्षणस्य सृष्टिर्नाम क्षणस्य साक्षात् सृज्यत्वं वर्तते इति न क्षणे यद् अव्यवहितोत्तरत्वं तदिदानीं पुरुषबुद्ध्या खलु पुरुषप्रयत्नाधीनमेव वर्तते उत्सर्गोऽप्ययं वाचः सम्प्रदायप्रवर्तनात्मकः द्रष्टव्यः अनादिनिधनायाः अन्यादृशस्य उत्सर्गस्य असम्भवात् एवम् अनादिनिधनायाः वाचः अन्यादृशः उत्सर्गः नैव सम्भवति तथा नामरूपं च भूतानां कर्मणां च प्रवर्तनं वेदशब्देभ्य एवादौ निर्ममे समहेश्वरः समानः अर्थः सर्वेषां तु स नामानि कर्माणि च पृथक् पृथक् वेदशब्देभ्य एवादौ पृथक् संस्थाश्च निर्ममे इति च पृथक् संस्थाश्च निर्ममे संस्था इत्यनेन सोमसंस्था स्वीकर्तुं शक्यते संस्थाशब्दः रूपभेदग्राही इति वा टिप्पणम् रूपभेदग्राही इति वा टिप्पणी अस्तु यतः पूर्वस्य प्रसङ्गो नास्ति खलु एतं प्रजापतिः तत्र शस्त्रं स्तोत्रं शस्त्रं तत्प्रसङ्गे चेत् संस्था इति सोमसंस्था स्वीकर्तुं शक्यते अत्र इदानीं जात्यभिव्यञ्जकसंस्था अस्तु समीचीनं संस्थानविशेषः शरीरादिसंस्थानविशेषः संस्थाश्च निर्ममे इति च अपि च चिकीर्षितमर्थम् अनुतिष्ठं तस्य वाचकं शब्दं पूर्वं स्मृत्वा पश्चात् तमर्थम् अनुतिष्ठति इति सर्वेषां नः प्रत्यक्षमेतत् इदं लोकबुद्ध्यनुसारी च वर्तते यतोहि लोके कश्चित् स्रष्टा स्रष्टव्यम् अर्थं प्रथमतः बुद्धौ परिकल्प्य स्मृत्वा अनन्तरं किल सृजति तर्हि प्रजापतिरपि तथैव इत्यूहितुं शक्यते तथा प्रजापतेरपि सृष्टेः पूर्वं वैदिकाः शब्दाः मनसि प्रादुर्बभूवुः पश्चात् तदनुगतान् अर्थान् ससर्ज इति गम्यते तथा श्रुतिः स भूरिति व्याहरत् स भूमिमसृजत इत्येवमादिकाः भूरादिशब्देभ्य एव मनसि प्रादुर्भूतेभ्यः भूरादिलोकान् सृष्टान् दर्शयति स भूरिति व्याहरत् स भूमिम् असृजत प्रथमतः भूः इति उक्तवान् अनन्तरं भूमिं सृष्टवान् इत्यादि कथनेनापि इदमेव अवगम्यते किमात्मकं पुनः शब्दमपि इदानीम् अवान्तरविचारः अत्र अवान्तरविचारः आरभ्यते किञ्चित् पश्यामः समयः अस्ति स्फोटविचारः स्फोटवादः इदानीं प्रसक्तः स्फोटवादस्य का प्रसक्तिः इत्युक्ते शब्दप्रभवत्वम् उक्तं किल प्रपञ्चस्य शब्दप्रभवत्वं कथं व्याख्यातव्यम् इति च उक्तम् अत्र कश्चित् पृच्छति वैयाकरणः शब्दः स्फोटात्मकः इति स्वीक्रियतां तर्हि याः श्रुतयः शब्दप्रभवत्वं त्वे प्रमाणभूताः उपन्यस्ताः ताभिः श्रुतिभिः स्फोटात्मकस्यैव शब्दस्य प्रपञ्चकारणत्वम् उच्यते इति स्वीक्रियताम् स्फोटो हि शब्दतत्त्वं
तस्य जगत्कारणत्वञ्च स्फोटवादिभिः स्वीकृतमस्ति अनादिनिधनं शब्दतत्त्वं यदक्षरम् अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इति वाक्यपदीये आद्यः श्लोकः अनादिनिधनं ब्रह्म शब्दतत्त्वं ब्रह्मैव तत् अक्षरं विनाशरहितं ततः एव जगतः सृष्टिः प्रवर्तते इत्यस्ति। तर्हि ब्रह्मात्मकत्वं शब्दस्य आलोच्य तस्य जगदुपादानत्वमेव वदन्ति वैयाकरणाः। तदर्थं तर्हि तादृशं स्फोटात्मकं शब्दम् अभिप्रेत्य इमा श्रुतयः प्रवर्तन्ते इति कुतो न व्याख्यायते इत्याकारेण कश्चन पूर्वपक्षः उपस्थाप्यते। तदर्थं प्रथमतः स्फोटो नाम किञ्चित् अस्ति शब्दतत्त्वम् इति व्यवस्थापनीयं, तस्य खण्डनं च क्रियते। एवं प्रथमतः शब्दतत्त्वम् इति किञ्चित् कल्पयितुमेव न शक्यते। शब्दो नाम वर्णात्मक एव शब्दः इति भगवान् उपवर्षः इति सिद्धान्तः क्रियते। वर्णापेक्षया अतिरिक्तस्य शब्दतत्त्वस्य कल्पने एव प्रमाणं नास्ति। तस्मात् शब्दप्रभवत्वम् अस्मदुक्तरीत्या एव व्याख्येयं, न तु वैयाकरणोक्तरीत्या इत्येतदर्थम् अयं विचारः। किमात्मकं पुनः शब्दमभिप्रेत्य इदं शब्दप्रभवत्वम् उच्यते स्फोटम् इत्याह। स्फोटात्मकं शब्दमभिप्रेत्यैव प्रपञ्चस्य शब्दप्रभवत्वं श्रुत्या उच्यते, न तु भवदुक्तरीत्या इति पूर्वपक्षः। वर्णपक्षैः तेषाम् उत्पन्नप्रध्वंसित्वान् नित्येभ्यः शब्देभ्यः देवादिव्यक्तीनां प्रभवः इत्यनुपपन्नं स्यात्। वर्णात्मकः शब्दश्चेत् तेषाम् उत्पन्नप्रध्वंसित्वात् नित्येभ्यः शब्देभ्यः देवादिव्यक्तीनां प्रभवः इत्यनुपपन्नं स्यात्। तर्हि शब्दस्य प्रथमतः नित्यत्वं वक्तव्यं, नित्यत्वं च वर्णात्मकत्वे न घटते, अतः स्फोटात्मकः शब्दः इति कल्पनीयं। नित्यः कश्चन शब्दः कल्पनीयः अस्ति स्फोटः। तस्य च कल्प्यमानस्य प्रपञ्च उपादानत्वमेव यदि सम्भवति तदेव स्वीक्रियताम्। नित्यत्वात् उपादानत्वं घटते इति अभिप्रेत्य पृच्छति। उत्पन्नप्रध्वंसिनश्च वर्णाः प्रत्युच्चारणम् अन्यथा च प्रतीयमानत्वात्। वर्णाः उत्पन्नप्रध्वंसिनः प्रत्युच्चारणम् अन्यथा च प्रतीयमानत्वात् इति हेतुः। तथा हि अदृश्यमानोऽपि पुरुषविशेषः इत्युक्ते विजातीयप्रतीतिविषयत्वात् अन्यथा प्रतीयमानत्वात् नाम विजातीयप्रतीतिविषयत्वात् भिन्नाः विजातीयाः इति साध्यते। तथा हि अदृश्यमानोऽपि पुरुषविशेषः अध्ययनध्वनिश्रवणादेव विशेषतः निर्धार्यते देवदत्तोऽयमधीते यज्ञदत्तोऽयमधीते इति। वेदाध्ययनं श्रुत्वा सः न दृश्यते, तथापि अस्माकं परिचितश्चेत् अयं देवदत्तस्य अयं ध्वनिः इति ज्ञायते। न चायं वर्णविषयः अन्यथात्वप्रत्ययः मिथ्याज्ञानम्। इदं कुतः ज्ञायते इत्युक्ते उभयत्रापि अन्यथात्वं नाम वैलक्षण्यं। अस्मत् परिचितस्य शब्दः विलक्षणतया अवगम्यते, अत एव बहुषु पठत्सु अयं देवदत्तः पठति इति ज्ञायते। इदं मिथ्याज्ञानमिति वक्तुं न शक्यते, यथार्थं ज्ञानं बाधकप्रत्ययाभावात्। न चायं वर्णविषयः अन्यथात्वप्रत्ययः मिथ्याज्ञानं बाधकप्रत्ययाभावात्। वर्णविषयकः अयं वैलक्षण्यप्रत्ययः, अन्यथाप्रत्ययो नाम वैलक्षण्यप्रत्ययः, मिथ्याज्ञानं न, यतोहि तस्य बाधकं नास्ति। एकं जातम्। अनेन किं साधितम् इत्युक्ते वर्णाः अन्यथा प्रतीयन्ते, वर्णास्तु न नित्याः। तस्मात् वर्णात्मकत्वे सति शब्दस्य नित्यत्वं नैव वक्तुं शक्यते इति जातम्। न च वर्णेभ्यः अर्थावगतिर्युक्ता। शब्दः वर्णात्मकश्चेत् पदं वर्णात्मकं चेत् ततः अर्थावगतिरपि न युक्ता। सर्वम् एतत् सर्वं स्फोटवादिनां कोटिः। न ह्येकैकः वर्णः अर्थं प्रत्याययेत् व्यभिचारात्। यदि वर्णात्मकः शब्द एव अर्थप्रत्यायकः तर्हि एकैकोऽपि वर्णः अर्थप्रत्यायको वा उत समुदायः इति विकल्पः। एकैकः वर्णः अर्थं प्रत्याययति इत्युक्ते
घटः इति घकारोच्चारणमात्रेण अर्थप्रतीतिः स्यात् व्यभिचारः इति व्यभिचारः परन्तु न जायते इति कृत्वा व्यभिचारः अन्वयव्यभिचारः व्यतिरेकव्यभिचारोऽपि अस्ति न च वर्णसमुदायप्रत्ययः अस्ति क्रमवत्वात् वर्णानां तर्हि किं कर्तव्यं वर्णसमुदाय एव अर्थप्रत्यायकः इति वक्तव्यं तस्मात् वर्णसमुदायः पदम् इति वक्तव्यं तदिदं वक्तुं न शक्यते कुतः वर्णानां समुदायो नास्ति क्रमवत्वात् वर्णानां क्रमवत्वात् समुदायो नास्ति कोऽर्थः इति चेत् समुदायो नाम समूहः समूहः इति तदा वक्तुं शक्यते यदा युगपत् सन्ति एककाले अवस्थानमपेक्षते एककालावस्थानम् अपेक्षैव समुदायत्वप्रतीतिः उत्पन्नप्रध्वंसिनां वर्णानां समुदायस्तु न सिद्ध्यति क्रमवत्वाद् वर्णानां क्रमेणैव उत्पत्तिः एककाले उत्पत्तिः पूर्वपूर्ववर्णानुभवजनितसंस्कारसहितः अन्त्यः वर्णः अर्थं प्रत्याययिष्यति इति यद्युच्येत एवं वदेत् नैयायिकादयः वदेयुः पूर्वपूर्ववर्णानुभवजनितसंस्कारसहितः अन्त्यो वर्णः इदानीम् अर्थप्रत्यायकत्वम् एकस्यैव वर्णस्य इति पक्षः समुदायस्य न समुदायस्तु न सिद्ध्यति परन्तु आद्यस्य वर्णस्य मास्तु अन्त्यस्य वर्णस्य इति स्वीकुर्मः इदानीं व्यभिचारो नास्ति यतः अन्त्यस्य वर्णस्य अन्त्यत्वं कदा भवति पूर्वपूर्ववर्ण उच्चारणं विना न भवति तस्मात् पूर्वपूर्ववर्णानाम् उच्चारणम् अपेक्षते इति भविष्यति अतः घकारोच्चारणमात्रेण कृतिः न भवति घटः इत्येव वक्तव्यं घटबोधने कर्तव्ये घट इत्येव वक्तव्यं तत्र घट घकारोत्तरं टकारः वक्तव्यः इति सिद्ध्यति तथा च किं भवति उच्चारणमात्रेण कृतिः न भवति कृतकृत्यो न भवति कृतकृत्यो न भवति तत्र महाभाष्यकाराणां भाषा अस्तु पूर्वपूर्ववर्ण अनुभवजनितसंस्कारसहितः अन्त्यो वर्णः अर्थं प्रत्याययिष्यति पूर्वपूर्ववर्णाः उच्चारणीयाः तदानीं तेषाम् अनुभवाः भवन्ति अनुभवनाशे संस्कारस्तिष्ठति तादृशसंस्काराः इदानीम् अस्माकम् अपेक्ष्यन्ते तादृशसंस्कारसहितः संस्काराणाम् अनेकेषां संस्काराणां स्थितिकाले यः अन्तिमवर्णोच्चारणं करोति तस्मात् अर्थप्रत्ययो भवति एवञ्च अर्थप्रत्यायकत्वम् अन्तिमस्य वर्णस्य पूर्वपूर्ववर्णोच्चारणानुभवजनितसंस्कारसहितेन अन्तिमवर्णेन अर्थप्रत्ययो भवति इति यद्युच्येत तन्मा सम्बन्धग्रहणापेक्षः अपेक्षो हि शब्दः स्वयं प्रतीयमानः अर्थं प्रत्याययेत् धूमादिवत् शब्दः सम्बन्धग्रहणसापेक्षः अर्थं प्रत्याययति वा निरपेक्षः अर्थं प्रत्याययति वा इत्युक्ते सम्बन्धग्रहणसापेक्षः एव यथा धूमः वह्निं प्रत्याययति कुतः व्याप्तिरूपं सम्बन्धम् अपेक्षमाण एव व्याप्तिरूपसम्बन्धो न गृहीतः चेत् वह्निप्रत्यायकत्वं धूमस्य नास्ति इतिवत् यथा तथा वर्णानामपि शब्दस्यापि सम्बन्धग्रहण शक्तिग्रहः अर्थेन सह गृहीतशक्तिक एव खलु शब्दः एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकं स्मारयति इति वक्तव्यम् अस्तु तेन किं तथैव उच्यताम् इति चेत् न च पूर्ववर्णानुभवजनितसंस्कारसहितस्य अन्त्यवर्णस्य प्रतीतिरस्ति अप्रत्यक्षत्वात् संस्काराणाम् आम् इदानीं प्रतीयमान सम्बन्धविशिष्टतया सम्बन्धिप्रतीतिरपेक्षते खलु सम्बन्धविशिष्टसम्बन्धिप्रतीतिं विना एकसम्बन्धिज्ञानम् इति विधया अन्यग्राहकत्वम् उपपादयितुं न शक्यते सम्बन्धविशिष्टसम्बन्धिप्रतीतेरपेक्षणात् व्याप्तिविशिष्टधूमः प्रतीयते अत एव वह्निप्रत्ययो भवति तद्वत् इदानीम् अर्थसम्बन्धित्वविशिष्टस्य शब्दस्य प्रतीतिरपेक्षते अर्थसम्बन्धित्वविशिष्टः कः शब्दः अर्थप्रत्यायकः इति चेत् अन्तिमवर्णः इत्युक्तं केवलम् अन्तिमवर्णो वा केवलम् अन्तिमवर्णश्चेत् सः अन्तिमवर्ण एव केवलम् उच्चार्यताम् अर्थप्रत्ययो भवति वा न भवति तर्हि पूर्वपूर्व अनुभवजनितसंस्कारविशिष्ट अन्तिमवर्णः इति वक्तव्यं पूर्वपूर्व अनुभवजनितसंस्कारविशिष्टस्य अन्तिमवर्णस्य प्रतीतिरेव न भवति कुतः अन्तिमवर्णः एव सम्बन्धी तस्य ज्ञानं च न भवति कुतः संस्कारस्य अप्रत्यक्षत्वं विशेषणस्य अप्रत्यक्षत्वे विशिष्टस्य अप्रत्यक्षत्वं तस्मात् विशेष्यम् स्वरूपं सत्कारणमिति वक्तुं शक्यते खलु न शक्यते न शक्यते शब्दस्य स्वरूपेण अर्थप्रत्यायकत्वं केनापि नाङ्गीक्रियते शब्दस्य न संस्कारस्य
संस्कारस्यापि न भवति तद्विशेषणविशिष्टस्य नाम यद्रूपापन्नस्य अर्थप्रत्यायकत्वं तद्रूपापन्नस्यैव प्रतीतिरपेक्षते यथा धूमस्थले चिन्त्यतां व्याप्तिविशिष्टस्य धूमस्य ज्ञानं वह्निप्रत्यायकम् इत्यत्र व्याप्तिरपि ज्ञातव्या खलु व्याप्तिः स्वरूपसति उपयुज्यते इति न अत्र संस्कारः धूमे वस्तुगत्या वह्निव्याप्तिरस्ति इत्येतावन्मात्रेण अगृहीतव्याप्तिमतः पुरुषस्यापि धूमदर्शनेन वह्निनिमित्तिर्भवति वा न भवति अतः व्याप्तिस्तु स्वरूपसति नोपयुज्यते व्याप्तिज्ञानम् अपेक्षते इति वत् इत्युक्ते संस्कारस्य विशेषणत्वं स्वीक्रियते इति कृत्वा अयं क्लेशः आम् अतः प्रतीतिविषयत्वं वक्तव्यं तथैव मास्तु उपलक्षणत्वं स्वीक्रियतां संस्कारोपलक्षित अन्तिमवर्णविषयकज्ञानं तन्नोक्तम् इदानीम् उपलक्षणत्वं न वक्तव्यमित्येव यतोहि धूमस्थले कथं दृश्यतां यदा किञ्चित् विशेषणविशिष्टस्य प्रत्यायकत्वम् उच्यते तद्विशेषणस्यापि प्रतीतिरपेक्षते विशेषणस्तु अप्रतीयमानः तत्र विशिष्टप्रत्यायको न भवति इत्येव दृष्टं तस्मात् प्रतीयमानत्वमेव अवश्यं कल्पनीयं नाम सम्बन्धिनः प्रतीतिरपेक्षते सम्बन्धिनः सर्वांशेन प्रतीतिरपेक्षते आम् अपेक्षते इदानीम् एकसंस्कारविशिष्ट अपरवर्णज्ञानं सम्बन्धीति उच्यते चेत् तत्र संस्कारस्यापि ज्ञानमपेक्षते विशिष्ट इत्युक्ते उपलक्षणतया विशेषणत्वे सत्यपि अपेक्षते ज्ञानं प्रत्यक्षज्ञानम् इति मास्तु किं परोक्षज्ञानमपि पर्याप्तं प्रत्यक्षज्ञानमिति निर्बन्धं न कुर्मः परोक्षज्ञानं पर्याप्तं परन्तु तदपि न भवति इत्युच्यते इदानीं संस्कारो जातः इति तु पश्चात् अर्थप्रत्ययेनैव अनुमातुं शक्यते संस्कारः यदि स्मृतिं जनयेत् तर्हि अन्या रीतिः सा कोटिः न आगता इदानीं संस्कारविशिष्टः अन्तिमवर्णः इत्येव उक्तं संस्कारजन्यस्मृतिविशिष्टः इति नोक्तं संस्कारविशिष्टः अन्तिमवर्णः इति कोटिः तिष्ठति इदानीं तत्र इदं दूषणं युज्यते न च पूर्ववर्णानुभवजनितसंस्कारसहितस्य अन्त्यवर्णस्य प्रतीतिरस्ति अप्रत्यक्षत्वात् संस्काराणां कार्यप्रत्यायितैः संस्कारैः सहितः अन्त्यो वर्णः अर्थं प्रत्याययिष्यति इति चेत् कार्यप्रत्यायितैः कार्येण अनुमितैः इत्यर्थः नाम कार्यम् अर्थज्ञानम् एवम् अर्थज्ञानरूपं कार्यं स्मृतिरूपं वा कार्यम् अर्थज्ञानमित्येव वक्तव्यम् अस्तु अर्थज्ञानरूपं यत् कार्यं तेन कार्येण प्रत्यायितैः अनुमितैः संस्कारैः सहितः अन्त्यो वर्णः अर्थं प्रत्याययिष्यति इति चेत् न संस्कारकार्यस्यापि स्मरणस्य क्रमवर्तित्वात् संस्कारस्य कार्यं किं स्मरणमिति वक्तव्यम् एवं संस्कारकार्यस्यापि स्मरणस्य क्रमवर्तित्वात् किं स्मरणं तत् वर्णस्मरणम् आम् तदपि क्रमेणैव भवति युगपन्न भवति न संस्कारकार्यं स्मरणं मध्ये जायते इति कल्पयामः एवं तत्तत् वर्णस्मरणं मध्ये जायते एवं स्वीकर्तव्यं मया किमुक्तं पूर्वम् अर्थप्रत्ययः इत्युक्तं तेन प्रयोजनं नास्ति यतः अर्थप्रत्ययात् पूर्वम् इदम् अपेक्षते पदार्थप्रत्ययो न कार्यम् इदानीं संस्कारस्य कार्यं पदार्थप्रत्ययः इति न वक्तव्यं स्मरणं खलु संस्कारस्य कार्यं तथा कल्पनीयं तर्हि अर्थप्रत्ययात् पूर्वं अधस्तात् एवं कार्यम् अर्थधीः तस्यां जातायां संस्कारप्रत्ययः तस्मिन् जाते सति परस्पराश्रयेण दोषयति अन्योन्याश्रयः कुत्र उक्तः टिप्पणी रत्नप्रभायां परन्तु भाष्यकारैः अन्योन्याश्रयम् उक्त्वा न खण्डितं खलु स्मरणस्य क्रमवर्तित्वात् संस्कारकार्यम् अर्थप्रत्ययः इति उच्यते चेत् अन्यानपि दोषान् वक्तुं शक्नुमः संस्कारकार्यम् अर्थप्रत्ययः इत्युक्ते अर्थविषयकसंस्कारो न अयं किन्तु वर्णविषयकसंस्कारः संस्काराणां स्मृतिहेतुत्वमेव क्लुप्तम् यद्विषयकः संस्कारः तद्विषयां स्मृतिं जनयति इत्येव क्लुप्तं तद्विहाय अर्थप्रत्ययः संस्कारस्य कार्यम् इत्युक्ते तत् प्रथमतः कल्पनीयम् एकं कल्पनागौरवम् इत्यपरमपि दूषणं वक्तुं शक्यते
अन्यश्च यदि अन्योन्याश्रयः रत्नप्रभायां सः अपि अस्ति यतः अर्थप्रत्ययरूपकार्यात् पूर्वं संस्काराणां अवगमः अपेक्षते अनुमातुं शक्यते संस्कारः अनुमातुं शक्यते एवं संस्कारज्ञानम् अर्थप्रत्ययात् पूर्वमपेक्षते इत्युक्ते अनुमानलिङ्गं कथं ज्ञातं भवति इत्युक्ते एतादृशसंस्कारज्ञाने सत्येव भवति अन्योन्याश्रयः ज्ञायते खलु अर्थप्रत्ययरूपकार्येण संस्कारः अनुमातव्यः संस्कारम् अनुमाय संस्कारविशिष्ट अन्तिमवर्णज्ञानेन अर्थप्रत्ययः सम्पादनीयः इति अन्योन्याश्रयः भविष्यति भाष्ये तन्नास्ति भाष्ये किमस्ति तर्हि संस्कारकार्यं स्मरणम् इति स्वीकुर्मः एतत् उपरिकोटिः भवितुमर्हति संस्कारकार्यं स्मरणं तच्च वर्णानामेव स्मरणम् इदानीं संस्कारस्य स्मृतिजनकत्वम् इति सामर्थ्यमपि न उल्लङ्घ्यते अतः वर्णानुभवजनितसंस्कारैः वर्णविषयकस्मृतिर्जायते तादृशस्मृतिविशिष्टः अन्तिमवर्णः अर्थं प्रत्याययिष्यति इति कल्पयामः इदानीम् अन्योन्याश्रयो नास्ति प्रसिद्धसामर्थ्य उल्लङ्घनं नास्ति परन्तु एवम् उच्यते चेदपि तस्य खण्डनं संस्कारकार्यस्यापि स्मरणस्य क्रमवर्तित्वात् संस्काराः क्रमेण खलु उत्पन्नाः तत् कार्यमपि क्रमिकमेव भविष्यति तेन किं भवति इत्युक्ते तद्वैशिष्ट्यं वक्तुं न शक्यते युगपत् न शक्यते इति युगपत् वर्ण सकलवर्णविषयक स्मृतिः वक्तुं न शक्यते विशेषणत्वं इयं युक्तिः समीचीना नास्ति सिद्धान्ती खण्डयिष्यति का युक्तिः इति चेत् संस्कारस्य क्रमिकत्वेन स्मरणस्यापि क्रमिकत्वमिति नियमो नास्ति इति सिद्धान्तिना वक्ष्यते तदिदानीं न आलोचनीयं तद् सिद्धान्तिनां खण्डनं यदि आच्छाद्यते तर्हि अत्र आशयः वक्तुं शक्यते पूर्वपक्षी किं मन्यते संस्काराः क्रमिकाः खलु तर्हि तज्जन्यं स्मरणमपि क्रमिकम् इति कृत्वा एककालावच्छेदेन सकलवर्णविषयकस्मरणम् इति उपपादयितुं न शक्यते इत्युक्त्वा खण्डयति परन्तु अत्र विशेषणतावच्छेदकसम्बन्धः अन्यः इति भिन्नकाली नाम तदुत्तरकालीन विशेषणतावच्छेदकसम्बन्धः किमपि भवतु अस्माकं किमपेक्षते युगपत् सर्वविषयकवर्णस्मरणम् अपेक्षते युगपत् सकलवर्णविषयकस्मरणम् अन्तिमवर्ण उच्चारणं च अपेक्षते पूर्वपूर्ववर्णानुभवजनितसंस्काराः तत्तद्वर्णविषयकम् एकं स्मरणं सकलवर्णविषयकम् एकं स्मरणं जनयन्ति संस्काराः तादृशस्मरणविशिष्ट अन्तिमवर्णश्रवणम् अर्थप्रत्ययं जनयति इति कल्पना अवगतं वा एतत् युज्यते वस्तुगत्या युज्यते परन्तु पूर्वपक्षी किं चिन्तयति एवं न निरूपयितुं न शक्यते यतोहि संस्काराणां स्मृतीनां युगपदुत्पत्तिः नास्ति न भवति इति पूर्वपक्षिणाम् आशयः तथा नास्ति इत्युक्ते सिद्धान्तः आगमिष्यति युगपदविद्यमानत्वे सत्यपि तत्र विशेषणं संस्काराः क्रमेण खलु उत्पन्नाः तर्हि स्मृतिरपि क्रमेणैव भवति इति उत्सर्गः कश्चन वर्तते तं स्वीकृत्य खण्डयति पूर्वपक्षी तथा च क्रमिक सकलवर्णविषयकस्मरणं युगपत् न भवति तत्र स्मृतीनां भिन्नकालीनत्वे सत्यपि युगपत् नास्ति चेदपि विशेषणत्वं घटते खलु तत्र कः क्लेशः ज्ञानमपेक्षते खलु विशेषणत्वं घटतां विशिष्टस्य ज्ञानमपेक्षते अपेक्षते तदपेक्षते सम्पादयितुं शक्यते भिन्नेन सम्बन्धेन सम्पादयितुं शक्यते येन केनापि सम्बन्धेन न ज्ञायते इति वक्तव्यं तेन सम्बन्धेन तस्य ज्ञानमपेक्षते ज्ञानविषयता अपेक्षते इत्येव मुख्यं सकलवर्णविषयकं ज्ञानं युगपदस्ति वा न वा तदस्ति इत्युच्यते चेत् सर्वं सिद्ध्यति नास्ति चेत् न सिद्ध्यति तस्मात् स्फोट एव शब्दः नास्ति इति मत्वा पूर्वपक्षी उपसंहरति तस्मात् स्फोट एव शब्दः नाम वर्णात्मको न किन्तु स्फोटात्मकः इत्यस्य अर्थः कः वर्णात्मकैः शब्दैः अभिव्यङ्ग्यमानः अन्यः कश्चन पदार्थः कल्पनीयः यः स्फोटो नाम
बुद्धौ अभिव्यज्यते वर्णानां क्रमेण उच्चारणे जाते शब्दः वर्णापेक्षया व्यतिरिक्तः बुद्धौ अभिव्यज्यते स एव शब्दतत्त्वम् इति उच्यते सः नित्यः तस्य अभिव्यक्तिमात्रम् उत्पत्त्यादिकं नास्ति एवञ्च वर्णैः स्फोटात्मकस्य शब्दतत्त्वस्य अभिव्यक्तिः अभिव्यक्तेन स्फोटेन अर्थस्य अभिव्यक्तिः इति जातं वर्णानां वर्णात्मकस्य शब्दस्य कुत्र उपयोगः स्फोटस्य अभिव्यक्तौ उपयोगः अभिव्यक्तश्च स्फोटः अस्माकं कृते अर्थं प्रत्याययति स्फोटाभिव्यञ्जकत्वमपि निरूपणीयं तैः तत्र क्लेशः पुनः भविष्यति वर्णानां स्फोटाभिव्यञ्जकत्वं तर्हि कथम् इत्युक्ते अस्माभिः अर्थाभिव्यञ्जनार्थं या प्रक्रिया कल्प्यते सा सर्वापि प्रक्रिया त्वया कल्पनीया इति तदेव अस्माभिः कल्प्यते इत्येव खण्डनं सुलभम् अस्तु इदानीं खण्डनं मास्तु इदानीं स्फोटः स्थापनीयः प्रथमतः तस्मात् स्फोट एव शब्दः समयः जातो वा इदम् अत्र किञ्चित् पङ्क्तिचतुष्टयं कृत्वा उपसंहारं कुर्मः स च एकैकवर्णप्रत्ययाहितसंस्कारबीजे अन्त्यवर्णप्रत्ययजनित परिपाके प्रत्ययिनि एकप्रत्ययविषयतया झटिति प्रत्ययो भासते स्फोटस्य स्वरूपम् उक्तं सः किं करोति स्फोटः एकैकवर्णप्रत्ययाहितसंस्कारबीजे अन्त्यवर्णप्रत्ययजनितपरिपाके प्रत्ययिनि प्रत्ययिनि इत्युक्ते प्रत्ययवति आत्मनि अन्तःकरणे इति वा स्वीक्रियताम् प्रत्ययवान् प्रत्ययी प्रत्ययः अस्य अस्ति इति प्रत्ययी ज्ञानाधिकरणं यथा शास्त्रम् आत्मा वा अन्तःकरणं वा स्वीक्रियतां तत्र आत्मनि इति वदामि इदानीम् आत्मनि कीदृशे आत्मनि एकैकवर्णप्रत्ययाहितसंस्कारबीजे संस्कार एव बीजं यस्मिन् सः संस्कारबीजे तस्मिन् आत्मनि किं भवति पूर्वमेव उच्चरितानां वर्णानाम् एकैकवर्णप्रत्ययाहितसंस्काराः सन्ति संस्कारवति आत्मनि अन्त्यवर्णप्रत्ययजनितपरिपाके तस्य संस्कारस्य कश्चन परिपाकः अपेक्षते कः परिपाकः स्मृतिजननस्वरूपयोग्यत्वम् अभिव्यक्तिः इत्यर्थः अभिव्यक्तिः न उद्बोधः उद्बोधः परिपाकशब्दार्थः उद्बोधकं किम् अन्तिमवर्णप्रत्ययः अन्तिमवर्णप्रत्ययजनितपरिपाकः उद्बोधो जायते तादृशपरिपाके प्रत्ययिनि एकप्रत्ययविषयतया झटिति प्रत्ययो भासते कः स्फोटः वर्णाः न वर्णानां स्फोटाभिव्यञ्जकत्वम् उक्त्वा स्फोटः प्रतिभासते इत्युक्तं वर्णास्तु अनेके परन्तु स्फोटस्तु एकः अत एव इदम् एकं पदम् इत्यपि व्यवहारः निरूपयितुं शक्यते स्फोटस्य एकत्वात् वर्णानां पदत्वे वर्णानाम् अनेकत्वात् एकं पदमिति न स्यात् गौणव्यवहारो वा स्यात् यथा व्रीहिपुञ्जे एको व्रीहि इतिवत् कथञ्चित् एकं जलं जलधारायाम् इदम् एकं जलम् इत्यादिवत् योजनीयं स्यात् तद्वत् अत्र स्थितिर्नास्ति अत्र तु स्फोटस्यैव शब्दत्वात् स्फोटश्च एकः युगपद अवभासते झटिति प्रत्ययो भासते अवभासकं किम् इत्युक्ते पूर्वपूर्ववर्ण प्रत्यय संस्कारवति अन्तिमवर्णप्रत्ययः यदा जायते तर्हि प्रत्ययिनि आत्मनि एकप्रत्ययविषयतया एकमिदं पदम् इत्यादि पद अभिप्रायरूपेण तर्हि इदं स्फोटविषयकज्ञानम् अनुभवात्मकं वा स्मरणात्मकं वा इदानीं प्रत्यक्षमिति वक्तव्यं प्रत्यक्षं वा एवं प्रत्यक्षमिति वक्तव्यम् अवभासते इत्युक्तं प्रत्यक्षप्रतीतिरेव स्वीकृता एकप्रत्ययविषयतया झटिति प्रत्ययो भासते नाम पूर्वपूर्ववर्णसंस्कारसहित अन्तिमवर्णज्ञानं तत्र उद्बोधकम् उद्बोधकसमवधाने सति तत्र स्फोटविषये केषां संस्काराणाम् उद्बोधकं पूर्वपूर्ववर्णानुभवजनितसंस्काराणाम् उद्बोधकं तर्हि
अन्तिमवर्णज्ञाने सति पूर्वोक्तदोषाः न सन्ति वा इत्युक्ते न सन्ति इति वक्तव्यं खलु तेनैव आक्षिप्ताः ये दोषाः वर्णात्मकशब्दवादिनाम् उपरि आक्षिप्ताः दोषाः न सन्ति वा इत्युक्ते कथञ्चित् न सन्ति इति वक्तुं शक्यते यतः पूर्वपूर्ववर्ण अनुभवजनितसंस्काराणाम् उद्बोधमात्रं भवति उद्बोधमात्रेण स्फोटः अभिव्यज्यते उद्बोधकञ्च उक्तम् उद्बोधकेन स्फोटः अभिव्यज्यते इति उक्तं तर्हि किञ्चित् प्रसिद्धसामर्थ्योल्लङ्घनं कर्तव्यं तावदेव सः एकः दोषः अस्ति प्रसिद्धसामर्थ्यं नाम वर्णानुभवजनितसंस्कारस्य वर्णस्मरण जनकत्वमेव क्लुप्तम् इदानीम् उद्बोधकसहितस्यापि वर्णस्मृतिजनकत्वं नोच्यते किन्तु स्फोटाभिव्यञ्जकत्वं वक्तव्यं तच्च सामर्थ्यान्तरं कल्पनीयं तत् कल्पयामः अनुभवजनकत्वं कल्पनीयं तत् कल्पयामः इत्येव तं कल्पयामः न चायम् एकप्रत्ययः वर्णविषया स्मृतिः इदानीम् अयं घटपदः एकः अयमिदं घटपदम् एकम् इत्येवं एका प्रतीतिर्जायते घटपदमिदम् एकं पदम् इति प्रतीतिः इयं प्रतीतिः वर्णविषया स्मृतिः इति भवता वक्तव्यं स्यात् घट इत्यादि वर्णविषया स्मृतिः वर्णानां समुदायभावस्तु नास्ति भवतापि कथञ्चित् वर्णविषया स्मृतिः इति वक्तव्यं स्यात् तन्न वक्तुं शक्यते न च अयम् एकप्रत्ययः वर्णविषया स्मृतिः वर्णानाम् अनेकत्वाद् एकप्रत्ययविषयत्वानुपपत्तेः तावदेव वर्णानाम् अनेकत्वाद् एकप्रत्ययविषयत्वानुपपत्तेः तस्य च एकप्रत्ययो नाम एकः इति प्रत्ययः तथा विवक्षा अस्ति एकः इति प्रत्ययस्य विषयो न भवति अनेके वर्णाः तत्र एकः इति प्रतीतौ समुदायगतम् एकत्वमेव प्रतीयते इति वक्तुं न शक्यते युगपदवस्थानं समुदाये एव नास्ति युगपदवस्थानं समुदाये एव नास्ति यदि समुदायगतम् एकत्वम् उच्यते तर्हि क्लेशो इयं जलधारा इत्यादिवत् योजयितुं शक्यते अनेकेषु जलकणेषु इदमेकं जलम् इति समुदायगतम् एकत्वम् आदाय इति तद् वक्तुं शक्यते कुतः एकदेशस्थाः जलकणाः वर्तन्ते कूपादौ अत्र युगपत् स्थितिर्नास्ति तर्हि समुदायस्यैव अविद्यमानत्वात् समुदायगतम् एकत्वम् आदाय अयं व्यवहारः इत्यपि न स्यात् अतः भ्रमः इति वक्तव्यम् आपतति तस्मात् असदिबाधके भ्रमत्वं वारणीयं न एवं तदेव वारणीयम् अतः एकः इति प्रत्ययः एकप्रत्ययः एकः शब्दः अयम् इति प्रत्ययस्य विषयो न भवति तद्विषयत्वं नोपपद्यते तस्य च वर्णानाम् अनेकत्वाद् एकप्रत्ययविषयत्वानुपपत्तेः तस्य च प्रत्युच्चारणं प्रत्यभिज्ञायमानत्वान् नित्यत्वं प्रत्युच्चारणं प्रत्यभिज्ञायमानत्वान् नित्यत्वं तस्य स्फोटस्य प्रत्युच्चारणं स एव स्फोटः प्रत्यभिज्ञायते यदा यदा घटः घटः इति उच्यते तदा घटस्फोटः पदस्फोटः इति वक्तव्यं सः तथैव प्रत्यभिज्ञायते भेदप्रत्ययस्य वर्णविषयत्वात् भेदप्रत्ययः वर्णविषयकः अयं च एकः तस्मात् नित्यात् शब्दात् स्फोटरूपात् अभिधायकात् क्रियाकारकफललक्षणं जगदभिधेयभूतं प्रभवति एवञ्च एवं तर्केण नित्ये स्फोटात्मके शब्दे सिद्धे ततः प्रभवत्वं स्वारसिकमेव जगतः तथैव उच्यताम् उपपादयितुं शक्यते इति कथञ्चित् प्रयोजकत्वं कल्पनीयं नास्ति इति कश्चित् इति इतः परम् अनन्तरं श्वः एतस्य खण्डनं कृत्वा पुनः पूर्वपक्षं अस्य पुनरुत्थापनमस्ति पुनः खण्डनमस्ति ग्रन्थे तथैव क्रमः अस्ति प्रतिपदं स्फोटः भिद्यते वा प्रतिपदं तत्र स्फोटवादः दुरूहः भोः अन्ततो गत्वा वाक्यस्फोटः एक एव मुख्यः इत्युच्यते वाक्यस्फोटः मुख्यः वाक्ये पदानि कल्पितानि इति कृत्वा कल्पनया प्रतिपदं स्फोटः भिद्यते इति वक्तुं शक्यते भवतां प्रश्नः प्रतिपदं स्फोटो भिद्यते वा इत्युक्ते घटपदेन अभिव्यज्यमानः स्फोटः अन्यः पटपदेन अभिव्यज्यमानः स्फोटः अन्यः इति वक्तव्यं किल इति वक्तव्यं तथैव इत्येव अहं समाधानं वदामि परन्तु इदमपि समाधानं कथम् अवगन्तव्यं नाम पदम् इति यदस्ति तदेव काल्पनिकम् इति तेषाम् अभिप्रायः अस्ति पदम् इति यद् उच्यते तदपि काल्पनिकं वाक्यमेव मुख्यं
वाक्यं खलु अन्ततो गत्वा निराकाङ्क्षा अर्थप्रतिपादकम् इति कृत्वा अखण्डवाक्यार्थस्फोटः एक एव स्वीक्रियते तत्र लोकव्यवहारानुसारं पदे वाक्ये पदानि कल्पितानि कल्पितानि इत्यस्य कः अर्थः कल्पितानि इत्युक्ते गामानय घटमानय इत्युच्यते खलु तत्र गामानय इत्येव वाक्यं गामानय घटमानय इति यदा पृथक् वाक्यप्रयोगः श्रूयते तत्र गामानय इति एकमेव वाक्यं तत्र पदविभागो नास्ति इत्येव मन्यतां परन्तु अस्ति इति प्रतीयते अस्माकं घटमानय इत्यत्र मानय इति पृथक् श्रुतं मानय तर्हि घट इति तर्हि अन्यत् पदम् इति प्रतीयते वस्तुगत्या गामानय इति एकं तावदेव तत्र अखण्डमेव तत् परन्तु कश्चित् खण्डो वर्तते इति प्रतीयते कुतः तत्रैव विद्यमाना एका अनुपूर्वी अन्यत्रापि वाक्ये वाक्यावयवत्वेन श्रूयते तर्हि अत्र किञ्चित् बुद्धिपूर्वकं विभागं परिकल्पयामः वयं घटपदं किं पटपदं गोपदम् इत्यादि पदानां परिकल्पनं कर्तव्यमिति प्रतीयते अवश्यं लोकव्यवहाराय अपेक्षते इति कृत्वा परिकल्पनं कृत्वा यथा पश्यन्तु नो चेत् बालानां प्रतीतिर्भवति खलु बालाः पदविभागं न जानन्ति प्रथमतः यदा व्युत्पन्नाः भवन्ति तदानीं वाक्यमेव तेषां तत्र पदानि सन्ति इति पश्चात् तेषां व्युत्पत्तिर्जायते मध्ये अतः बालप्रतीतिम् अनुसृत्य अस्माभिः ज्ञातव्यम् इति अखण्डवाक्यमेव अर्थप्रत्यायकम् अतः अखण्डवाक्यस्फोटः एकः नित्यः इति वदन्ति तद्विषये इदानीं सोऽपि स्फोटः प्रतिवाक्यं भिद्यते खलु सः स्फोटः प्रतिवाक्यं विद्यते वा इत्युक्ते पुनः तदुपरि गन्तव्यं स्यात् वाक्यत्वम् इति एकं जातिस्फोटः अत एव तत् किञ्चित् दुरूहमस्ति सकलेषु वाक्येषु यतः अन्ततो गत्वा एक एव स्फोटः परं ब्रह्मैव इति पर्यन्तं नेतव्यं चेत् इदं लौकिकव्यवहारयोग्यं न भवति सकलेषु वाक्येषु वाक्यत्वमेकं तदेव वाक्यत्वमेव स्फोटः इत्येवं प्रकल्प्य किमपि कुर्वन्ति तावद्दूरं चिन्तनं मास्तु इदानीं लोकव्यवहारानुसारेण पदस्फोटः इत्येव चिन्त्यते प्रथमतः पदस्फोटः वर्णस्फोटः इत्यपि उच्यते वर्णस्फोटो नाम प्रकृतिप्रत्ययादि विभागं कृत्वा पदे पुनः विभागं कृत्वा वर्णस्फोटः इत्युच्यते प्रकृत्यंशः प्रत्ययांशः इत्यपि विभागं कुर्वन्ति सर्वोऽप्ययं काल्पनिको विभागः इत्येव रीतिः तेषां तर्हि इदानीं तु वयं जगत्कारणत्वं कस्य स्फोटस्य वर्तते तत्र नाम जगत्कारणत्वम् एकस्य वक्तव्यम् एकस्तु इदानीं वाक्यम् इत्युक्ते अपि वाक्यं भिद्यते तदुपरि अपि एकं धर्मं प्रकल्प्य समानां जातिं प्रकल्प्य अथवा एवं स्वीक्रियते काल्पनिकं पदस्फोटः काल्पनिकः स्वीक्रियते खलु तत्र घटपदस्फोटः यः वर्तते तस्य घटरूप अर्थं प्रति कारणत्वम् इति प्रत्येकं कारणत्वं तथा नोच्यते तदपि नोच्यते तत् किञ्चित् आगमिककल्पना सा किं भवति इत्युक्ते किमपि आगमस्मृतिः भवति तदनुसारेण आगमिकानां कल्पनं तत् आवश्यकमेव वैयाकरणानां एतत् सर्वं सूत्रकारेण उक्तमिति न भाष्यकारेण किञ्चित् सूचितं तद् भर्तृहरिणा प्रपञ्चितं तदादाय इदानीन्तनानां व्यवहारः अस्ति भर्तृहरिस्तु एतेषां भगवत्पादानामपि पूर्वतनः भर्तृहरि पूर्वतनः वाक्यपदीयकारः इतोपि पूर्वतनः अतः तत्र वर्तते इदं सर्वं तदादाय एते इदानीम् अस्माकं भाष्यकाराः निरूपयन्ति तत् खण्डयन्ति च मीमांसाभाष्येपि अस्य खण्डनमस्ति ततोपि पूर्वमस्ति तत् भर्तृहरेः स्फोटवादः शाबरभाष्यादपि प्राग् वर्तते शाबरभाष्यम् इतः प्राग् वर्तते शाङ्करभाष्यात् प्राग् वर्तते अस्तु तत्र इदानीं प्रकृते विचाराय यावदपेक्षितं तावदेव वदामि पदस्फोटमादाय इदानीं चर्चा पदस्फोटमादाय चर्चा क्रियते चेत् जगत्कारणत्वं कस्य उच्यते पदस्फोटः जगत्कारणत्वं पदस्फोटस्य नोच्यते परन्तु अनया रीत्या जगत्कारणीभूतस्फोटस्सिद्ध्यति तत् कया रीत्या इति तु तत्रैव व्युत्पत्तिः प्राप्तव्या तदीया प्रक्रिया तत्र पठनीया कथञ्चित् अस्तु
तत् केनचित् उच्यते चेदपि सम्यक् व्युत्पत्तिर्न भवति अस्माकं किमपि काल्पनिकं वर्णनं ते कुर्वन्ति तत् तदीयग्रन्थः पठ्यते चेत् सम्यक् इति अवबोधो भवति इति न चिन्त्यतां किञ्चित् तेषां व्यवहारः अवगन्तुं शक्यते तावदेव उपपत्तिसहितम् अवगन्तुं शक्यते इति न चिन्त्यतां तादृशानि कानिचित् वाक्यानि सन्ति तदादाय प्रकल्पितं किमपि सिद्धान्तं वयं श्रोतुं शक्नुमः नागेशादिग्रन्थेषु अवगन्तुं शक्यते अस्तु ओम शन्नो भवत्पर्यमा